ओम श्री गुरुभ्यो नमः। हरि ओम। प्राक्कक्षायां व्यापारमात्रं धात्वर्थः इति प्राचीनतार्किकमतं दृष्टं। तत्र दोषः अपि उद्भावितः आसीत्। इदानीं वैयाकरणानां पक्षः फलव्यापारो धात्वर्थः इति वैयाकरणमतम्। अतः उभयं फलं व्यापारश्च धात्वर्थः, उभयत्र च प्रत्येकं शक्तिः न। अतः ओदनादिपदार्थस्य एकदेशान्वयशङ्का। अतः यस्मात् पूर्वं तावत् त्यजिगम्योः पर्यायत्वम् एवम् आपत्तिः उक्ता अस्ति, तादृश आपत्तिः मा भूदित्येतदर्थम् उभयं धातोः एव अर्थः भवतु। उभयं नाम फलम् एवञ्च व्यापारः इत्येतदुभयं धातोः एव अर्थः। फलं व्यापारश्च धात्वर्थः, उभयत्र च प्रत्येकं शक्तिः। फलावच्छिन्ने व्यापारे एका शक्तिरिति न, फले पृथक् शक्तिः, व्यापारे च पृथक् शक्तिः इत्येवं स्वीक्रियते। प्रत्येकं शक्तिः, शक्तिद्वयमित्यर्थः। फले अन्या, व्यापारे अन्या शक्तिः। किमर्थम् एवं भिन्ना भिन्ना शक्तिरिति स्वीक्रियते इति चेत् ओदनादिपदार्थस्य एकदेशान्वय दोषवारणार्थं। यदि फलावच्छिन्ने व्यापारे एका शक्तिः स्वीक्रियेत तर्हि फलम् इति धात्वर्थ एकदेशः भवति। फलावच्छिन्ने व्यापारे एका शक्तिश्चेत् फलम् एकदेशः भवति। तस्मिन् एकदेशे ओदनादिपदार्थस्य अन्वयः वक्तव्यः स्यादित्येवम् आपत्तिरस्ति। कर्मपदार्थस्य कर्मत्वादीनां फले अन्वयः अस्ति, अतः तादृश एकदेशान्वयः भवति। अतः तद्वारणार्थम् एवं स्वीक्रियते इति। तत्र ओदनादिपदार्थस्य इत्येवं कर्मत्वम् इत्युक्तं। द्वितीयार्थः कर्मत्वमिति। यदा तु कर्मणि प्रयोगः वर्तते, ओदनः पच्यते इति यदि उच्यते तर्हि प्रथमार्थः ओदनः भवति। प्रातिपदिकार्थमात्रे प्रथम इत्यस्ति इति कृत्वा तादृशप्रथमार्थस्य ओदनस्य तत्र धात्वर्थे अन्वयः वक्तव्यः। वैयाकरणमते धात्वर्थे सर्वेषां कारकाणाम् अन्वयः अस्ति इति। कारकाणां नाम विभक्त्यर्थानां सर्वेषां धात्वर्थे अन्वयः अस्ति। तर्हि प्रथमार्थः ओदनः पच्यते इत्यस्मिन् स्थले प्रथमार्थः ओदनः अस्ति। तत्र ओदनस्य फले अन्वयः वक्तव्यः, प्रथमार्थस्य फले अन्वयः वक्तव्यः। तथा सति एकदेशान्वयः भवति इत्येवं दोषः स्यात्। अतः प्रत्येकं शक्तिः स्वीक्रियते। प्रत्येकं शक्तिः स्वीक्रियते चेत् फले अन्या शक्तिः, व्यापारे अन्या शक्तिरिति। तर्हि फलम् एकः पदार्थः, व्यापारः अपरः पदार्थः। फलस्य पदार्थ एकदेशत्वं नास्ति, स्वतः पदार्थत्वमेव अस्ति इति कृत्वा ओदनस्य अन्वयः वक्तुं शक्यते इत्येवं। कर्तरिप्रयोगे तु ओदनं पचति इत्यस्मिन् स्थले कर्मत्वस्य फले अन्वयः। अतः यथा उभयत कर्मणि प्रयोगे ओदनस्य अन्वयः, कर्तरिप्रयोगे ओदननिष्ठकर्मत्वस्य अन्वयः इत्येवम्। अतः तादृश ओदनादिपदार्थस्य एकदेशान्वयशङ्कावारणार्थम् उभयत्र प्रत्येकं शक्तिः स्वीक्रियते इति भावः। तयोश्च जन्यजनकभावः संसर्गः। तत्र फलस्य व्यापारस्य च मध्ये जन्यजनकभावः संसर्गः इत्येवं। नाम फलजनकः व्यापारः इत्येवं तत्र बोधो भवति। एतत् किमर्थम् उच्यते इति चेत् जन्यजनकभावेपि पुनः शक्तिः स्वीक्रियते इति नास्ति। एकेन पदेन बुध्यमानयोः द्वयोः अर्थयोः, द्वयोः पदार्थयोः अपि जन्यजनकभावरूपसंसर्गः सम्बन्धः अस्माभिः वक्तुं शक्यते। तत्र एकः समीचीनतया दृष्टान्तः अपि एवं मया प्रदर्शयितुं शक्यते। योगरूढस्थले एवं चिन्तयितुं शक्नुमः। पङ्कज इति शब्दः अस्ति, पङ्कजमिति शब्दः अस्ति इति स्वीक्रियते। तत्र पङ्कजशब्दात् योगानुरोधेनापि काचन उपस्थितिर्भवति, रूढ्यनुरोधेनापि काचन उपस्थितिर्भवति। योगानुरोधेन का उपस्थितिः इति चेत् पङ्कजनिकर्तृत्वप्रकारक पङ्कजनिकर्तृविशेष्यकः विशेषिका उपस्थितिर्भवति। योगानुरोधेन, योगशक्त्यनुसारेण एवं भवति। रूढ्यनुरोधेन तु पद्मत्वप्रकारक पद्मविशेषिका उपस्थितिर्भवति इत्येवम् उपस्थितिद्वयं, पदार्थद्वयम् इति चिन्तयितुं शक्नुमः। वस्तुतः किं पद्मम् एव पङ्कजनिकर्तृ अस्ति,
तथापि तत्र शक्ति नाम तथा योगशक्तिः रूढिशक्तिः इत्येवं शक्तिद्वयमस्ति इति कृत्वा योगानुरोधेन पङ्कजनिकर्तृत्वविशिष्टः पङ्कजनिकर्तृ रूढ्यनुरोधेन पद्मत्वविशिष्टं पद्म इत्येवमस्ति। तयोः यः सम्बन्धः अभेदः स च संसर्गविधैव बुध्यते इति कृत्वा पुनः योगरूढिस्थले योगार्थस्य रूढ्यर्थस्य च परस्परं तत्र संसर्गोऽपि पदेन बुध्यते इति वक्तव्यस्य अपेक्षा नास्ति। तद्वदत्रापि फले पृथक् शक्तिः व्यापारे पृथक् शक्तिः तयोर्मध्ये यः जन्यजनकभावसंसर्गः सः आकाङ्क्षामर्यादैव जन्यजनकभावः यः सः संसर्गविधयैव भातुं प्रभवति इति कृत्वा तत्र पुनः अन्या शक्तिः कल्पनीया इति निर्बन्धः नास्ति इत्यभिप्रायः अत्र द्योत्यते। तर्हि अत्र फलस्य विशेष्यत्वं वा व्यापारस्य विशेष्यत्वं वा जन्यजनकभावः इत्यदि उच्यते। कश्चित् विशेष्यः अपेक्षते किल इति चेत् उच्यते व्यापारविशेष्यकस्य बोधः। व्यापारस्यैव फलं जनकतासम्बन्धेन व्यापारे अन्वेति एवम् अंशः अत्र द्योतितो भवति इति। तत्रैव कर्मकारकातिरिक्तसर्वकारकाणाम् अन्वयः कर्मकारकस्य च फले। तत्रैव नाम व्यापारे एव सर्वेषां कारकाणाम् अन्वयः धातुना बुध्यमाने व्यापारे एव सर्वेषां कारकाणाम् अन्वयः स्वीक्रियते इति। सर्वेषां कारकाणाम् इत्यस्य सङ्कोचः कृतः कर्मकारक अतिरिक्त सर्वकारकाणाम् इत्येवं। किमर्थं कर्मकारातिरिक्तत्वम् इति उच्यते इति चेत् कर्मकारकस्य फले अन्वयः अस्ति। पूर्वम् अस्माभिः अयमंशः दृष्टः अस्ति ओदनादिपदार्थस्य इत्यत्र कर्मणि प्रयोगे ओदनपदार्थः फले अन्वेति कर्तरिप्रयोगे ओदननिष्ठं कर्मत्वम् ओदनं पचति इत्यत्र कर्मत्वं तत् फले अन्वेति इत्येवं रीत्या तत्र कर्मकारकस्य फलेन सह सम्बन्धः भवति। अतः कर्मकारक अतिरिक्तानि यानि यावन्ति सर्वाणि कारकाणि वर्तन्ते तेषां सर्वेषां धात्वर्थभूतव्यापारे एव अन्वयः स्वीक्रियते। तर्हि अयं व्यापारः नाम कः कोऽसौ व्यापारः इति चेत् तत्र उच्यते व्यापारश्च शरीरनिष्ठः भूत्कारादिः आत्मनिष्ठः प्रयत्नादिश्च तत्त्वेन वाच्यः। द्विविधोऽपि व्यापारः अत्र धातुनैव बुध्यते। द्विविधः व्यापारः इत्यनेन शरीरनिष्ठः आत्मनिष्ठः इत्येवं। शरीरनिष्ठव्यापारः भूत्कारादिः भूत्कारं तत्र अग्निज्वालानिष्पत्त्यर्थं क्रियमाण कर्मविशेषः अस्ति। आदिशब्देन अवस्रावणं तुल्युपरि पात्रस्थापनं तण्डुलप्रक्षालनम् इत्येतानि कर्माणि तत्र स्वीकर्तुं शक्यानि। आत्मनिष्ठव्यापारः इति प्रयत्नादिः इत्येवम् अत्र आदिपदेन इच्छा ज्ञानम् इत्येवं स्वीकर्तुं शक्यते। इत्येवं सर्वोऽपि शरीरनिष्ठः आत्मनिष्ठश्च सर्वोऽपि व्यापारः तत्र धातुना बुध्यते। तदपि कथं धातुना बुध्यते? तत्त्वेन बुध्यते इत्येवं तत्त्वेन वाच्यः। तत्त्वेन नाम भूत्कारत्वेन भूत्कारः अवस्रावणत्वेन अवस्रावणम् अनन्तरं चुल्युपरि धारणत्वेन धारणम् इत्येवं रूपेण यत्नत्वेन प्रयत्नत्वेन प्रयत्नः इत्येवं रूपेण तत्त्वेन ते सर्वेपि अर्थाः धातुना बुध्यन्ते इत्येव। तत्र तत्त्वेन प्रत्येकं किमर्थं तथा उच्यते? पाकत्वेन रूपेण सर्वेषां बोधो भवतु इति चेत् तत्र अनुगत एकधर्मान्तरस्य निर्वक्तुमशक्तेः। अनुगत नाम तादृशभूत्कारादि ये धर्माः वर्तन्ते चुल्लिपुरे स्थापनं तण्डुलप्रक्षालनम् इत्येवं रीत्या अवस्रावणपर्यन्तं ये धर्माः वर्तन्ते तेषां सर्वेषामपि धर्माणां नाम प्रयत्नः अपि तत्र अन्तर्भूतः। अतः ये धर्माः तेषां सर्वेषामपि ये व्यापाराः तेषां सर्वेषामपि अनुगतः कश्चन एकः धर्मः नास्ति तेषां व्यापाराणाम् इति कृत्वा तत्र पृथक् पृथक् तत्त्वेनैव बोधः स्वीक्रियते इत्येवम्। अनुगत एकधर्मान्तरस्य अन्यः कश्चन एकः धर्मः एतेषु अनुस्यूतः अस्ति इति निर्वक्तुम् अशक्तेः तथा वक्तुं न शक्यते। अतः एते सर्वेपि पदार्थाः तत्त्वेनैव बुध्यन्ते इत्येवम्। भूत्कारे क्रियात्वमस्ति चेत् प्रयत्ने क्रियात्वं नास्ति प्रयत्ने गुणत्वमस्ति चेत् भूत्कारे गुणत्वं नास्ति इत्यनुगतः एकः धर्मः एतेषां न भवति इत्येवम् अभिप्रायः अस्ति। अत्र एवं प्रश्नः अपि अनुगत एकधर्मः वक्तुं शक्यते। विक्लृप्ति जनकत्वम् इत्येवं विक्लृप्ति जनकत्वम् इत्यदि वक्तुं शक्यते किल इत्येवं च
तत्र जनकत्वं फूत्कारे अस्ति चेदपि प्रयत्ने नास्ति, प्रयोजकत्वम् अस्ति। प्रयोजकत्वम् इति स्वीक्रियते चेत् प्रयत्ने घटते, फूत्कारादिषु न घटते इत्येवम्। उभयसाधारण्येन विक्लित्तिप्रयोजकत्वं विक्लित्यनुकूलत्वम् अनुकूलत्वं च जन् कारण कारण कारणप्रयोजक उभयसाधारणं भवति अनुकूलत्वम् इति तादृशविक्लित्ति विक्लित्तिप्रयोजकत्वम् इत्येवं किञ्चित् निरूप्यते चेत् एवम् अनुगतधर्मः वक्तुं शक्यते, श्रमः नास्ति। परन्तु विक्लित्तिरूपं फलं तेन पदेन धातु नाम बुद्धमेव अस्ति। विक्लित्तिः इत्येवमर्थः धातुना बुद्धः एव अस्ति अत्र, प्रत्येकं शक्तिः फलं व्यापारः इत्येवं। तर्हि विक्लित्तिः इति बुध्यते, तद् जन्यजनकभावः इत्येवम् अत्र पुनः संसर्गविधये एव जनकत्वमप्यवगम्यते। तद् अतिरिक्ततया शक्यतावच्छेदकं वक्तव्यं। नाम फले अतिरिक्ता शक्तिः कल्पिता, फले अन्या शक्तिः, व्यापारे अन्या शक्तिः। व्यापारनिष्ठशक्यतावच्छेदकः धर्मः कः इति चेत् पुनः शक्त्यन्तरस्य यः विषयः फलमिति तदादाय अत्र निर्वचनं क्रियते। तर्हि फले अतिरिक्ता शक्तिः किमर्थम्? व्यापारनिष्ठशक्यतावच्छेदकविवक्षिप्रविष्टत्वेनैव फलस्य बोधो भवति इति कृत्वा पुनः फले अतिरिक्ताशक्तिकल्पनम् अनपेक्षितं स्यात्। तदपेक्षया एकदेश व्युत्पत्ति एव तत्र प्रकृतस्थले एकदेशेऽप्यन्वयः स्वीक्रियते इति व्युत्पत्तेरेव सङ्कोचः कर्तुम् उचितः इत्येवं श्रमः भवेत्। अतः तत्र फलम् अनादायैव धर्मः वक्तव्यः। तथा तु सङ्कोचः कल्पयितुं न शक्यते। पूर्वं सङ्कोचः कल्पनीयः आपतेति इत्युक्तं, तथा तु सङ्कोचः कल्पयितुं न शक्यते। अतः एकदेशान्वयः इत्यादिकं वक्तुं न शक्यते, पृथक् पृथक् शक्तिरिति वक्तव्यम्। तस्मात् शक्त्यन्तरस्य विषयीभूतं फलम् आदाय अत्र व्यापारनिष्ठशक्यतावच्छेदकस्य ग्रहणं कर्तुं न शक्यते। अतः विक्लित्ति अनुकूलत्वम् इत्यादि तत्र न ग्राह्यं। तदनादाय अन्यः कश्चन धर्मः तत्र स्वीकार्यः, तथा तु धर्मः नोपलभ्यते इत्येवम्। अतः अनुगत एकधर्मान्तरस्य निर्वक्तुम् अशक्तेः। अस्तु, तर्हि इदानीं श्रमः कः? एते सर्वेपि पदार्थाः फूत्कारादयः यत्नादयः तत्त्वेन फूत्कारत्वेन यत्नत्वेन रूपेण यदि धातुना बुध्यन्ते तर्हि सर्वकारकव्यापाराणां तत्त्वेन वाच्यत्वे नानार्थकत्वापत्तिः। तत्र सर्वे अनेके व्यापाराः वर्तन्ते। इदानीं तत्र काष्ठेन स्थाल्याम् ओदनं चैत्रः पचति इत्येवं स्वीक्रियते चेत् तत्र प्रत्येकं कारकस्य व्यापारः भिन्नः भिन्नः। चैत्रस्य व्यापारः अन्यः। चैत्रस्य चुल्ल्युपरि पात्रस्थापनं, तण्डुलप्रक्षालनम् अनन्तरम् इत्येवं रूपेण चैत्रस्य व्यापारः अन्यः। ओदनस्य व्यापारः कश्चन अन्यः वर्तते। विक्लित्त्यादि रूपः अन्यः कश्चन व्यापारः अस्ति। विक्लित्तिः इत्यपेक्षया तादृश यदा जलं भवति, जले ओदनं नाम तण्डुलः स्थापितः यः सः एवं चलनम् आरभते। वृत्ता एवं यतोहि जले तत्र वह्निः प्रविष्टश्चेत् जलस्य तप्ततादशायां जले तत्र गतिर्भवति। गतिर्नाम एवं चलनमस्ति इति कृत्वा पुनः तत्र स्थापितस्य तण्डुलस्यापि चलनं भवति। अयं तण्डुलवृत्तिव्यापारः इत्येवं स्वीकर्तुं शक्यते। तस्यापि कश्चन व्यापारः अस्ति। एवञ्च काष्ठानामपि कश्चन व्यापारः अस्ति, वह्न्युत्पादनमित्येवं रीत्या। तदुत्तरकाले स्थाल्याः अपि कश्चन व्यापारः अस्ति, तण्डुलजलादीनां तत्र अधःपतनाभावः इति तादृशधारणरूपव्यापारः स्थाल्याः वर्तते। इत्येवं रूपेण प्रत्येकं कारकस्य एकः कश्चन व्यापारः भवत्येव। तर्हि अत्र सर्वोऽपि शरीरनिष्ठः आत्मनिष्ठः इति सर्वोऽपि व्यापारः धातुना बुध्यते इत्यदि उच्यते तर्हि नानार्थकत्वं स्यात्। तत्त्वेन वाच्यत्वे अङ्गीक्रियमाणे नानार्थकत्वं स्यात्। फूत्कारत्वेन फूत्कारोऽपि बुध्यते, प्रयत्नत्वेन प्रयत्नोऽपि बुध्यते। तर्हि अनेकाः शक्तयः कल्पिताः इति नानार्थकत्वं स्यात् इत्येवम् आपत्तिः। नानार्थकत्वम् इष्टापत्तिरेव, यतोहि अनुगतधर्मः एकः न लभ्यते। अतः नानार्थकत्वम् इष्यते एव। तत्र अनुपपत्तिर्नास्ति इति यदि उच्यते, इष्टापत्तौ वा सर्वकारकाणां प्रथमान्ततापत्तिः। यतोहि सर्वेषां कारकाणां व्यापाराः बुध्यन्ते, तत्त्वेन बुध्यन्ते इति यदि उच्यते, तत्र तादृशव्यापारस्य बोधात्
तादृश तत्तद्व्यापारकर्तॄणाम् आख्यातेन उपस्थापनात् सर्वत्र प्रथमा स्यात् अभीत सामान्यतः प्रथम अभीतकारके भवति इत्यभिप्रायेण अभीतकारके प्रथम इति तर्हि सर्वेषां व्यापाराः तत्र बुद्धाः तदनुकूल नाम तादृशबुद्धाः वर्तन्ते इति कृत्वा व्यापाराश्रयः कर्ता तर्हि तादृशकर्तृत्वमपि तत्र बुद्धमेव अस्ति तर्हि तत्तद्व्यापार आश्रयीभूतानाम् इदानीम् उक्तं चलनरूपव्यापारः एवं पात्रस्य अन्तः जलमपि एवं चलति एवञ्च अस्यापि चलनं भवति ओदनतण्डुलस्यापि तद्व्यापारः प्रति सः कर्ता अस्ति तण्डुलः कर्ता अस्ति एवञ्च धारणरूपव्यापारं प्रति स्थाली कर्त्री अस्ति अग्नि निष्पादनांशे काष्ठस्य कर्तृत्वमस्ति इत्येवं रूपेण सर्वेषां कारकाणां ये ये व्यापाराः तत्तद्व्यापारं प्रति तानि तानि कारकाणि कर्तृभूतानि भवन्ति इति कृत्वा पुनः आख्यातेन कर्तुः अभिधानमस्ति इति सर्वत्र प्रथमायाः आपत्तिरस्ति इत्येवं शङ्का तत्र उच्यते नानार्थत्वेपि यत्कारकव्यापाराणां यदा विवक्षा तदा तेषामेव बोधः तदादावेव बुद्धिस्थस्य पूर्वं न च इत्यारभ्य एतावत्पर्यन्तम् अंशद्वयम् आदाय तत्र विचारः कृतः नानार्थकत्वम् आपद्यते तत्त्वेन वाच्यत्वे अङ्गीक्रियमाणे नानार्थकत्वम् आपद्यते इत्येकः दोषः उक्तः आसीत् तादृशनानार्थकत्वं स्वीक्रियते चेत् अपरः दोषः सर्वकारकाणां प्रथमान्तत्वं स्यात् इत्येवं तत्र प्रथमः अंशः स्वीक्रियते एव नानार्थकत्वं स्वीक्रियते एव इत्येवं द्वितीयांशः अग्रे उत्पाद्यते नानार्थकत्वं स्वीक्रियते अतः नानार्थत्वेपि इत्येवं नानार्थत्वेपि सर्वे व्यापाराः सर्वदा बुध्यन्ते इति निर्बन्धो नास्ति इति उच्यते नानार्थकत्वमस्ति एव तथापि सर्वे व्यापाराः सर्वदा बुध्यन्ते इति नास्ति तत्र किं नियामकम् इति चेत् यत्कारकव्यापाराणां यदा विवक्षा तदा तेषामेव बोधः यत्कारकव्यापाराणाम् इदानीं चैत्रवृत्तिव्यापारस्य बोधः यदा विवक्षितः चैत्रः पचति इति भवति तदा तेषामेव बोधः भवति तादृशधातुना चैत्रवृत्तिव्यापाराः ये वर्तन्ते तेषामेव व्यापाराणां बोधो भवति स्थालीपचति इति यदि प्रयोगः क्रियते अग्रे अयं प्रयोगः उपपाद्यते स्थालीवृत्तिधारणरूप व्यापारः एव धातुना बुध्यते इत्येवमस्ति अतः यस्य कारकस्य व्यापारः यदा विवक्ष्यते तदा तादृशव्यापाराणामेव धातुना बोधः स्वीक्रियते इदं कथं भवति सर्वे धातोः अर्थाः वर्तन्ते एव तर्हि यदा यस्य विवक्षा तदा तेषामेव बोधः इति कथं भवता उपपादयितुं शक्यते इत्यत्र एकः समीचीनः दृष्टान्तः उच्यते तदादावेव बुद्धिस्थस्य इत्येवं तत्र तच्छब्दस्य घटः अस्ति तमानय इत्यादिषु घटत्वेन घटः अर्थः पटः अस्ति पटमानय तमानय इत्यादौ पटत्वेन पटः अर्थः तद् रूपम् इत्यत्र रूपत्वेन रूपं तस्य अर्थः भवति अतः एतेषु स्थलेषु तत्र तत्त्वेन तदादिना बुध्यते इत्यनुभवसिद्धं तथा सति तच्छब्दस्य अनेकाः शक्तयः भवन्ति घटत्वेन घटे पटत्वेन पटे इति तर्हि अनेके अर्थाः सर्वदा प्रतीयन्ते वा इति चेत् न प्रतीयन्ते किं तत्र नियामकम् इति चेत् वक्तुः यथा विवक्षा तथा तत्र तच्छब्देन बुध्यते इति तदेव उक्तं बुद्धिस्थस्य तदादावेव बुद्धिस्थस्य इत्येवं तच्छब्देन कस्य बोधो भवति बुद्धिस्थस्य यथा बोधो भवति तद्वदत्र धातुना बुद्धिस्थस्यैव व्यापारस्य बोधो भवति विवक्षितस्यैव व्यापारस्य बोधो भवति तच्छब्दस्थले वक्तुः यत्र तात्पर्यं वक्तृबुद्धिविशेष विषयतावच्छेदकत्वम् इत्येवम् अनुगमकाले तथा उच्यते वक्तृबुद्धिविशेषः वक्तुः यः बुद्धिविशेषः वर्तते यथा नाम तत्र वस्तुतः इच्छाविशेषः इत्येवं वक्तुः यथा इच्छा अस्ति तदनुरोधेन अत्र भवति इत्येवं तत्र परन्तु तत्र बुद्धिविशेषः इत्येवम् उच्यते तादृशविशेषविषयीभूतः यः स एव तदादिपदेन बुध्यते यथा आदिशब्देन सर्वनाम्नां ग्रहणं कर्तुं शक्यते तद्वदत्रापि सम्भवति इति अतः नानार्थकत्वम् अङ्गीक्रियते सर्वदा सर्वेषां व्यापारां बोधः इति निर्बन्धः नास्ति यत्कारकव्यापारस्य यदा विवक्षा तेषामेव व्यापाराणां तत्र धातुना बुध्यते
धातुना बोधः भवति, व्यापाराणां धातुना बोधो भवति इत्येवं स्थितिः तत्र दृष्टान्तोऽप्युक्तः। इदानीं यः द्वितीयः दोषः सर्वकारकाणां प्रथमान्ततापत्तिः इति सः एतन्निरूपणेनैव वारितो भवति। अतः उक्तं तत्कारकस्यैव च तदा प्रथमान्तत्वं। यतोहि व्यापाराश्रयः कर्ता धातूपात्त प्रधानव्यापाराश्रयत्वमेव कर्तृत्वं। धातूपात्तप्रधान नाम विवक्षितव्यापारः यन्निष्ठव्यापारः तत्र बुद्धः अस्ति, यन्निष्ठकारकव्यापारस्य यत्र विवक्षा अस्ति स एव व्यापारः धातुना बुध्यते। तादृशव्यापार बुध्यमानः यः धातुपात्तः नाम धातुना बुध्यमानः यः प्रधानभूतव्यापारः तदाश्रयत्वं सर्वस्य इदानीं नास्ति। यतोहि स्थाल्यां काष्ठैः ओदनं पचति इत्यादिषु स्थलेषु, तण्डुलं पचति इत्यादिषु स्थलेषु अत्र चैत्र पुरुषवृत्तिव्यापाराः एव विवक्षिताः इति कृत्वा तादृशधातुना ते एव व्यापाराः तत्र बुध्यन्ते। चुल्युपरि धारणारभ्य अवस्रावणपर्यन्तं ये व्यापाराः, अधसन्तापनम् अवस्रावणमित्यादयः ये व्यापाराः ते एव व्यापाराः धातुना बुध्यन्ते इति कृत्वा तादृशधातुपात्ताः ये प्रधानभूताः व्यापाराः तदाश्रयत्वं चैत्रस्यैव अस्ति, ओदनस्य वा काष्ठस्य वा स्थाल्याः वा न वर्तन्ते, व्यापारः नास्ति तत्र इति चेत् तदाश्रयत्वं नास्ति इति कृत्वा चैत्रस्यैव तत्र कर्तृत्वं प्रथमान्तत्वं च वक्तुं शक्यते इत्येव। अतः तत्कारकस्यैव तदा प्रथमान्तत्वं। किमर्थं धातुपात्त प्रधानव्यापाराश्रयत्वं कर्तृत्वं, तादृशकर्तृत्वम् आख्यातेन बुध्यते, अभिधानं च अस्ति, अभिधाने सति प्रथमा भवति। अतः यत्कारकव्यापारः बुद्धः तादृशव्यापाराश्रयत्वरूपं कर्तृत्वमेव आख्यातेन बुध्यते। अतः तत्कारकवृत्तिकर्तृत्वमेव यत्कारकवृत्तिव्यापारः बुद्धः तत्कारकवृत्तिकर्तृत्वमेव तत्र अभिहितमस्ति इति कृत्वा तस्यैव प्रथमान्तत्वं साधयितुं शक्यते इत्येवम् अभिप्रायः। अत एव स्थालीपचति इत्यादि प्रयोगोऽपि विवक्षायां सङ्गच्छते। स्थालीपचति नाम कः अर्थः? स्थाल्यां पचति इत्येव स्थितिरस्ति, स्थितिः सैव अस्ति, परन्तु स्थालीगतव्यापारः एव तत्र विवक्षितः, धातुना विवक्षितः अस्ति इति स्थितिः। तर्हि स्थालीगतव्यापारः कः इति चेत् जलतण्डुलादीनाम् अधः पतनाभाव अर्थं धारणं, तादृशधारणं स्थाल्याः व्यापारः अस्ति। तादृशधारणरूपव्यापारः क्वचिद्धातुना यदा विवक्ष्यते तर्हि तत्र तादृशस्थालीवृत्ति नाम अधिकरणवृत्तिव्यापारः तत्र विवक्षितः अस्ति, धातुना विवक्षितः। अतः धारणरूपव्यापारः एव बुध्यते। अवस्रावणं वा अधःसन्तापनं वा इति ते व्यापाराः नैव बुध्यन्ते। तादृशधातुपात्तः यः प्रधानव्यापारः धारणरूपव्यापारः जलतण्डुलादिधारणरूपव्यापारः अथवा ओदन धारणरूपव्यापारः, तादृशव्यापारस्य आश्रयत्वरूपं कर्तृत्वं तादृश स्थाल्याः एव वर्तते इति कृत्वा तत्र स्थालीगतकर्तृत्वस्य उपादानमस्ति, अभिहितत्वमस्ति इति कृत्वा स्थलीपदादनन्तरं प्रथम उपपादयितुं शक्यते। तस्मात् स्थालीपचति इति प्रयोगोऽपि विवक्षायां सङ्गच्छते। विवक्षायां नाम स्थालीगतव्यापारः धातुना बुध्यताम् इत्येवं विवक्षायां सत्यं, तथा स्थालीपचति इति प्रयोगस्यापि प्रामाणिकत्वम् इष्यते एव इत्येवम् अत्र उक्तमस्ति। अतः सर्वोऽपि व्यापारः धात्वर्थः इत्येव भवतु। अत्र उपपादनं कृतं यः दोषः उक्तः आसीत् सः वारितः। नानार्थकत्वं चेत् इष्टापत्तिः। तत्र विवक्षानुरोधेन केषाञ्चिदेव व्यापाराणां प्रति इति तदादिशब्दवत् तत्र उपपादयितुं शक्यते। सर्वेषां प्रथमान्तत्वम् यद् आपादितं तदपि अत्र वारितं, विवक्षा आनीता अस्ति इति कृत्वा यस्य व्यापारः बुध्यते तस्यैव कर्तृत्वम्, अतः तत्रैव प्रथम इत्येवम् अत्र उपपादनं कर्तुं शक्यते। अतः न कश्चन दोषो वर्तते इति कृत्वा सर्वोऽपि व्यापारः धातोरर्थः भवतु इत्येवं। तर्हि आख्यातार्थः कः? यतोहि यत्नः आख्यातार्थ इत्येवं तत्र स्वीक्रियते चेत् इति अन्यैः स्वीक्रियते, परन्तु यत्नोऽपि तत्र शरीरनिष्ठ आत्मनिष्ठव्यापार इत्येवं रूपेण उक्त्वा आत्मनिष्ठव्यापारः इत्यनेन यत्नः गृहीतः एव अस्ति। तर्हि पुनः किं भवति अत्र आख्यातार्थः कः इति पुनः यत्नः गृहीतः नाम धातुना यत्नः बुद्धः एव अस्ति। तर्हि आख्यातस्य कः अर्थः इत्येवं प्रश्नः स्यात्। तदर्थमुच्यते आख्यातार्थस्तु यगादिविकरणस्थले कर्म, शपादिविकरणस्थले कर्ता,
अकर्मकधातूत्तर यगादिविकरणस्थले च भावरूपः धात्वर्थः एव लः कर्मणि इत्याद्यनुशासनात्। तत्र सम्यक् उच्यते लः कर्मणि च भावे च कर्मकेभ्यः इत्यनुशासनम्। अतः तादृशकर्तरि कर्मणि च भावे लकाराः भवन्ति इत्युक्तत्वात् आख्यातस्य यगादिविकरणस्थले कर्म अर्थः भवति। यगादिविकरणमिति इति किम् अभिप्रेत्य इति चेत् सकर्मकधातूत्तर यगादिविकरणस्थले कर्म भवति। शबादिविकरणस्थले कर्ता तत्रापि अकर्मकधातूत्तर यगादिविकरणं वर्तते चेत् तत्र अग्रे भावरूपः अर्थः इत्याद्युच्यते। तावदपि कदाचित् तत्र कर्मकर्तृस्थले कर्ता अपि भवति। पच्यते ओदनः इत्येवं पच्यते ओदनः इत्यत्र कदाचित् अकर्मक धातूत्तर यगादि प्रत्ययः अस्ति चेत् तत्र विवक्षायां कर्ता अपि भवति। अतः सकर्मकधातूत्तर यगादिविकरणस्थले कर्म शबादिविकरणस्थले सामान्यतः कर्ता इतोपि कर्ता अन्येनापि बुध्यते। अकर्मकधातूत्तर यगादिविकरणस्थले कर्तापि कदाचित् बुध्यते कर्मकर्तृस्थले ओदन पच्यते ओदनः स्वयमेव इत्यादौ। किञ्च अन्यत्र विवक्षान्तरे अकर्मकधातूत्तर यगादिविकरणस्थले तत्र भावरूपः अर्थः भविष्यति इत्येवम्। अतः आख्यातस्य कर्म कर्ता भावः इत्येवम् अर्थः भवति। तत्र भेदेन तथा भवति। भावरूपः धात्वर्थः एव आख्यातेन अकर्मकधातोत्तरयोगादिविकरणस्थले धात्वर्थरूपभावः एव तत्र बुध्यते। भावरूपः धात्वर्थः एव इत्यनेन भावना इति अंशः वारितः अस्ति। किं तत्र प्रमाणं लः कर्मणि इत्यनुशासनमेव प्रमाणम् इति। धात्वर्थः एव इति अत्र संख्याकालादिकं तु अस्ति एव, भावना तु नास्ति। कर्ता कर्म भाव इत्येवम् इत्येतत् कृते अपि तत्र स्थलभेदेन भिद्यते इत्येव। सर्वेषां च धात्वर्थं प्रति योग्यसम्बन्धेन गुणत्वम्। सर्वेषाम् आख्यातेन बुध्यमानानां संख्याकालः अनन्तरं कर्तृकर्मादि अर्थानाम् अनन्तरं कारक अर्थ नाम कारकाणां च सर्वेषां धात्वर्थं प्रत्येव योग्यसम्बन्धेन गुणत्वं। योग्यसम्बन्धः संख्यान्वयति चेत् स्वाश्रय तत्र संख्यायाः कर्तरि अन्वयः वक्तुं शक्यते। कर्तुः अन्वयः अस्ति चेत् तत्र निष्ठत्वसम्बन्धेन अन्वयः, कर्मणः अन्वयः अस्ति चेत् पुनः फले अन्वयः वक्तव्यः भवति, अन्यसम्बन्धो भवति। कालः कालिकसम्बन्धावच्छिन्न वृत्तितासम्बन्धेन धात्वर्थे अन्वयति। कारकाणि निरूपकतासम्बन्धेन अन्वयं प्राप्नुवन्ति इत्येवं योग्येन सम्बन्धेन सर्वेषां पदार्थानां तत्र धात्वर्थे एव अन्वयः स्वीक्रियते इत्येवम्। भावप्रधानमाख्यातमिति स्मृत्य भावपदवाच्यधात्वर्थस्य आख्यातार्थं प्रति प्राधान्योक्तेः। कथं धात्वर्थं प्रति सर्वेषाम् अन्वयः स्वीक्रियते? प्रकृतिप्रत्ययो प्रत्ययार्थं सह ब्रूतः इत्यादिकमस्ति किल इति चेत् तत्र उच्यते तद् बाधकत्वेन अन्या स्मृतिरस्ति भावप्रधानमाख्यातमिति। तत्र भावो नाम धात्वर्थः। धात्वर्थः केवलशुद्धः भाव इत्यभिधीयते इत्येवं रीत्या भावशब्दस्य व्यापारः इत्यर्थः। स एव प्रधानं भवति। आख्यातान्तस्थले भावस्यैव प्राधान्यं भवति इत्येवं। नाम शुद्धस्य व्यापारस्यैव प्राधान्यं भवति, फलस्यापि नास्ति इत्येवं तत्र द्योतितो भवति। यतोहि तत्र शुद्धः केवलः इत्यत्र अंशः उक्तः अस्ति। तत्र धातुना फलमपि बुध्यते, अतः फलं न ग्राह्यं, शुद्धव्यापारः कारकरहितः इत्येवं रीत्या। अतः तस्यैव अत्र प्राधान्यम् इत्येवं रूपेण धात्वर्थस्यैव प्राधान्यम् उपपादयितुं शक्यते। तस्मात् भावपदवाच्यधात्वर्थस्य भावपदवाच्यमित्यनेन भावशब्दस्य भावनाबोधकत्वम् इति यन्मतं तद् दूषितं भवति। तस्य आख्यातार्थं प्रति प्राधान्योक्तेः अनेन भावस्यैव प्राधान्यम् इत्येवं रीत्या आख्यातार्थं प्रत्यपि धात्वर्थस्य प्राधान्यम् उच्यते इति। ननु प्रकृतिप्रत्ययः इत्यादि स्मृतिः वर्तते, इदं कथं तत्र इति चेत् विरोधः स्यात् किल इति प्रश्ने सति तत्र उच्यते प्रत्ययार्थप्राधान्यस्मृतिस्तु सुबादिविषया इति वैयाकरणाः। सामान्यविशेषभावः यदि चिन्त्यते भावप्रधानमाख्यातमिति निरवकाशतमस्ति, विशेषशास्त्रमस्ति।
प्रत्ययः प्रधानम् इति अन्यत्र सावकाशः अस्ति। एवञ्च सामान्यशास्त्रमस्ति। अतः अत्र प्रत्ययत्वेन प्रत्ययः गृहीतः, अत्र आख्यातत्वेन आख्यातं बुध्यते इति सामान्यविशेषभावः। सावकाशनिरवकाशभावोऽपि अत्र चिन्तयितुं शक्यते। तस्मात् प्रत्यार्थप्राधान्यस्मृतिः सावकाश अस्ति, एवञ्च सामान्यविषयिणी वर्तते इति कृत्वा तस्याः स्मृतेः विशेषस्मृति अतिरिक्तविषयकत्वं, विशेषस्मृतेर्यः विषयः तद्भिन्नविषयकत्वं पर्यवस्यति। विशेषस्मृतिः अस्ति भावप्रधानमाख्यातमिति, तस्याः स्मृतेर्विषयः आख्यातं धातुः इत्येतत्। तद् अतिरिक्तविषयकत्वं सुबादिस्थले सुबादिषु स्थलेषु प्रातिपदिकं सुबादि इत्येवं रीत्या तादृशस्थले कृत् प्रत्ययः तद्धितप्रत्ययः इत्येवं सर्वं स्वीकर्तुं शक्यते। तादृशस्थले प्रत्ययार्थस्य एव तत्र प्राधान्यं भवति। अतः सुबादिविषयकत्वेन तस्याः स्मृतेः सङ्कोचः इष्यते एव। सामान्यविशेषभावस्थले सङ्कोचात्मकः बाधः इष्यते एव, अतः अनुपपत्तिर्नास्ति इति वैयाकरणाः एवं स्वमतम् उपस्थापयन्ति इति। तदुत्तरकाले अत्र व्याख्यानानुरोधेनापि अत्र निरूपणमस्ति। व्याख्यानं वैयाकरणानां मतम् उपक्षिपति अत इति मतनिराकरणार्थम् आरप्स्यते इति। मण्डनमिश्र प्राचीननैयायिकमतयोर्दुष्टत्वादित्यर्थः। मण्डनमिश्रमते अनुपपत्तिः उक्ता अस्ति, प्राचीननैयायिकमतेऽप्यनुपपत्तिरुक्ता अस्ति। अतः तयोर्मतयोः दुष्टत्वात् वैयाकरणाः एवं निरूपणं कुर्वन्ति इत्येवं, दुष्टत्वात् एवम् आरब्धमित्येवं। फलावच्छिन्ने व्यापारे धातोः एकैव शक्तिः इति मतं दूषयति। तत्र फले व्यापारे च पृथक् शक्तिः इत्यस्ति। किमर्थं पृथक् शक्तिः, एकैव शक्तिर्भवतु इति चेत् तन्न युज्यते इति वक्तुम् उभयत्र च पृथक् शक्तिः। फलावच्छिन्ने व्यापारे एका शक्तिरिति मास्तु इति। उभयत्र नाम फले व्यापारे च इत्यर्थः। प्रत्येकं शक्तिः पृथक् शक्तिः, तत्प्रयोजनमाह नेति। न अतः ओदनादिपदार्थस्य एकदेश अन्वयशङ्का इत्येवम्। अतः अतः पृथक् शक्तिस्वीकारात् न अतः इत्यस्ति। अतः नाम पृथक् शक्तिस्वीकारादेव इत्यर्थः। एकदेशान्वयशङ्का। ओदनं पचति इत्यादौ ओदनादेः पदार्थैकदेशे विक्लित्यादौ अन्वयः इति शङ्का। ओदनं पचति, वस्तुतः ओदनं पचति इत्यदि उच्यते, ओदनादीनाम् एकदेशान्वयः इति न भवति, ओदननिष्ठकर्मत्वस्य भवति। अभिप्रायस्तु तथा, एकदेशान्वयः इत्यत्र तात्पर्यम्। ओदनं पचति इत्यादौ ओदनादेः पदार्थ एकदेशे विक्लित्यादौ अन्वयः स्यात्। यदि फलावच्छिन्नव्यापारः शक्यार्थः ओदनादीनां फले अन्वयः स्यात् एकदेशान्वयः प्रसज्येत। शक्तिवादिनां त्वयं दोषः एव इति भावः। नानाशक्तिवादिनां त्वयं दोषो नास्ति। भट्टोजिदीक्षितकौण्डभट्टादयः खण्डशक्तिवादिनः तन्मतेन इदम्। पृथक् शक्तिः इति खण्डशक्तिः इत्येवं स्वीकृत्य उच्यते। नागेशस्तु एकशक्तिवादी। नागेशमते तु एका एव शक्तिरस्ति, फलावच्छिन्ने व्यापारे एका एव शक्तिरिति। तयोः फलव्यापारयोः, तयोः जन्यजनकभावः संसर्ग इत्यस्ति, नाम तयोर्नाम फलव्यापारयोः संसर्गलभ्यः। जन्यजनकभावः संसर्गः इत्येवमस्ति, संसर्गलभ्यः इत्यपि पाठभेदः अस्ति। संसर्गलभ्य तयोश्च जन्यजनकभावः संसर्गः इति एकः पाठः, जन्यजनकभावः संसर्गलभ्यः इत्यपरः पाठः। संसर्गलभ्यः अतस्तदंशे अतिरिक्तशक्तिर्न कल्पनीया इति भावः। जन्यजनकभावेऽपि अन्या शक्तिर्भवतु इत्यादि अपेक्षा नास्ति। व्यापारविशेष्यकश्च बोधः इत्येवम्। अयमत्र विवेकः। व्यापारविशेषकबोधो भवति इत्यस्मिन् स्थले विवेकः उच्यते। केषां केषां मते कथं कथमस्ति इत्येवम्। दीक्षितादिमते पक्वस्तण्डुलः इत्यादौ कर्मकृत् समभिव्याहारे फलविशेष्यकः बोधः। पक्वस्तण्डुलः इत्यत्र कर्मणि कृत् प्रत्ययः अस्ति, अत्र क्तप्रत्ययः अस्ति, कर्मणि क्तप्रत्ययः अस्ति। अतः पक्वस्तण्डुलः इत्यादि कर्मकृत् समभिव्याहारः अस्ति।
कर्मकृत्समभिव्याहारः अस्ति इति कृत्वा तत्र फलविशेषकः बोधः स्वीक्रियते। अन्यत् तर्हि बोधः कथम् इति चेत् चैत्रनिष्ठव्यापारजन्य विक्लित्याश्रया भिन्नस्तण्डुलः, तत्र चैत्रेण पक्वस्तण्डुलः इति उच्यते। चैत्रनिष्ठव्यापारजन्य या विक्लित्तिः, व्यापारस्तु तत्र अस्ति, बुध्यते एव, धातुना बुध्यते एव, तथा चैत्रनिष्ठव्यापारजन्य विक्लित्याश्रय अभिन्न इत्येवं तत्र तण्डुलः इत्येवं बोधो भवति इति। कर्मकृत्समभिव्याहारे तथा बोधो भवति इत्येवं। यतोहि तत्र कर्मकृत् इत्यस्य आश्रयत्वम् इत्यर्थः यदि स्वीक्रियते, आश्रयः इत्यर्थः स्वीक्रियते, तर्हि व्यापाराश्रयस्तण्डुलः इति तु न भवति किल। तस्मात् तत्र फलस्य विशेषत्वं स्वीकृत्य फलाश्रयः इत्येवं, विक्लित्याश्रयः इत्येवं धातुना फलविशेषकः बोधो भवति। तर्हि फलं विशेषमस्ति चेत् क्तप्रत्ययेन अन्वयः स्वरसतः वक्तुं शक्यते। क्तप्रत्ययस्य आश्रयः इत्यर्थः, तर्हि फलाश्रयः इत्येवं वक्तुं शक्यते इत्येवम् अभिप्रायः अस्ति। तदतिरिक्तस्थले सर्वत्रापि व्यापारविशेषकः एव बोधः। कर्मणि कृत्प्रत्ययः यदा वर्तते तत्काले धातुना फलविशेषकः बोधो भवति, उपस्थितिर्भवति। तदतिरिक्त सर्वत्र व्यापारविशेषकः बोधः एव भवति। नाम तत्र भावे कृत्प्रत्ययो वा भवतु, कर्तरि कृत्प्रत्ययो वा भवतु, आख्यातं सामान्यतः तथा भवति चेदपि तत्र व्यापारविशेषकः एव बोधः। तर्हि तत्र कथं बोधः इति चेत् पचति, चैत्रः पचति इत्यादिषु स्थलेषु, चैत्रहोदनं पचति इत्यादिषु एकाश्रयकः विक्लित्त्यनुकूलो वर्तमानव्यापारः। पचति इत्येतावन्मात्रं स्वीकृत्य पचति इत्येतावन्मात्रेण एकत्वं तत्र बुध्यते। एकाश्रयकः व्यापारः विक्लित्त्यनुकूलो व्यापारः इत्येवं। तत्र आख्यातेन अनुगमात् आश्रये लक्षण, आश्रये शक्तिः, कदाचित् फलाश्रयत्वं कदाचित् व्यापाराश्रयत्वम्, अतः अनुगमात् आश्रयशक्तिः। तस्मात् एकत्वम् आश्रये अन्वेति, कर्तृरूप आश्रये अन्वेति, तादृश निष्ठव्यापारः इत्येवम्। अतः एकाश्रयकः व्यापारः स च विक्लित्त्यनुकूलः, विक्लित्तिः धातोः अर्थः अस्ति इति विक्लित्त्यनुकूलः, वर्तमानत्वं लटार्थः इत्येवं रूपेण कर्तृतिङन्ते बोधः। पच्यते इति कर्माख्याते च एकाश्रयिका च या विक्लित्तिः तदनुकूलव्यापारः इति बोधः। तत्र कर्माख्यातस्थलेपि व्यापारविशेषकः एव बोधो भवति इति दीक्षितादिमते। अतः एकाश्रयिका, अत्र एकत्वं कर्मरूप आश्रये अन्वेति। यतोहि अत्र कर्मण्याख्यातमस्ति इति कृत्वा फलाश्रयरूप, फलाश्रय आश्रयः एव तत्र बुध्यते, तच्च फलाश्रयरूपं कर्म एव। अतः तादृश एकत्वं कर्मण्यन्वेति। अतः एकाश्रयिका या विक्लित्तिः, इदानीम् आश्रयस्य फले अन्वयः अस्ति। पूर्वं तावत् आश्रयस्य व्यापारे अन्वयः कर्तृप्रयोगे, कर्तरिप्रयोगे, कर्मणि प्रयोगे आख्यातेन बुध्यमानस्य आश्रयस्य फले अन्वयः। अतः एकाश्रयकः आश्रयिकायाः विक्लित्तिः फले, विक्लित्तिः फलं, तदनुकूलव्यापारः इति कर्मणि प्रयोगे बोधो भवति इत्येवं। चैत्रः पाचकः इत्यत्र च विक्लित्त्यनुकूलव्यापाराश्रयः भिन्नश्चैत्र इति बोधः। पाचकः इत्यत्र विक्लित्त्यनुकूलव्यापारः पच धातोः अर्थः। अनन्तरं क्तप्रत्ययस्य कर्ता इत्यर्थः आश्रयः इति, तदभिन्नश्चैत्रः इत्येवं बोधो भवति इति दीक्षितादिमते निरूपणं कृतं। नागेशमते तु कर्मतिङन्ते फलविशेषकः बोधो भवति इत्येवं। फलस्यैव तत्र विशेषत्वं कर्मतिङन्ते इति। दीक्षितादिमते कर्मणि कृत्प्रत्ययः अस्ति चेत् फलस्य विशेषत्वं, कर्मणि आख्यातमस्ति चेत् व्यापारस्यैव विशेषत्वं। नागेशमते कर्मतिङन्ते फलविशेषकबोधः अतिरिक्ततया स्वीक्रियते इत्येवम् इति निरूपितम्। अनन्तरं तत्रैव कर्मकारकातिरिक्तसर्वकारकाणाम् अन्वयः इत्येवमस्ति। तत्रैव नाम धात्वर्थव्यापारे एव, व्यापारे एव अन्वयः। कर्मकातिरिक्त इत्यस्य फलं किमर्थं तद्भेदः निवेशितः इति चेत् कर्मकारकस्य च तत्र फले अन्वयः इत्येवमस्ति। तस्य तु इत्यर्थः। कर्मकारकस्य तु इति वक्तव्ये चकारः तत्र प्रयुक्तः। फलानुकूलव्यापारो धात्वर्थः, तदनुकूल आत्मनिष्ठः यत्नः आख्यातार्थे इति नैयायिकानां मीमांसकाञ्च मतम् अयुक्तम् इति ध्वनयन्नाः। नैयायिकानां मते यथा मीमांसकैः स्वीक्रियते तद्वत् फलानुकूलव्यापारः धातुना बुध्यते, तादृशव्यापारानुकूलः यत्नरूपव्यापारः आत्मनिष्ठः सः आख्यातेन बुध्यते इति यत् मतं नैयायिकमीमांसकयोः तन्नयुक्तम् इति ध्वनयन् व्यापारश्च शरीरनिष्ठः आत्मनिष्ठः इत्येवं तत्र भेदेन कथनं कृतमस्ति इति।
आत्मनिष्ठः इति फूत्कारादिव्यापारानुकूल आत्मनिष्ठ अनुकूलः आत्मनिष्ठः प्रयत्नादिश्च इत्येवम् तत्त्वेन नाम तत्तद्रूपेण तत्त्वेन ते सर्वे पदार्थाः बुध्यन्ते अत एव पचति इत्यतः फूत्कारत्व आधारसन्तापनत्वमिति न अधःसन्तापनत्वमित्यपेक्षते फूत्कारत्व अधःसन्तापनत्व चुल्युपरि धारणत्व यत्नत्वादिभिर्बोधः सर्वानुभवसिद्धः सङ्गच्छते फूत्कारत्वम् अधःसन्तापनत्वम् इत्येतं सर्वं सः कुर्वन्नस्ति इत्येवं तत्र बोधः सम्भाव्यते सर्वानुभवसिद्धः सङ्गच्छते अतः ते तत्त्वेन तत्र बुध्यन्ते इत्यर्थः वाच्यः विक्लित्तिरूपफलानुकूलत्वेन धातुवाच्यः एव इति सर्वेपि द्वैराश्येन वाच्यत्वे मानाभावादिति भावः नाम शरीरनिष्ठव्यापारः धातुना बुध्यते आत्मनिष्ठव्यापारः आख्यातेन बुध्यते इत्येवं द्वैराश्यं सम्पाद्य शरीरनिष्ठव्यापारमात्रं धातुना बुध्यते इति कल्पनायां किञ्चित् प्रमाणं नास्ति इत्येवं नन्वेवम् अननुगतत्वापत्तिः इति चेत् तत्र इष्टापत्तिः एव इति अनुगतधर्मान्तरं किञ्चित् निर्वक्तुम् अशक्तेः इत्यस्ति तत्र सर्वानुगत एकधर्मः तत्र वक्तुं न शक्यते अतः इष्टापत्तिरेव पुनः न चेति न चैवं सर्वकारकव्यापाराणां तत्त्वेन वाच्यत्वे इत्येवमस्ति तत्र न चेति अस्य प्रथमान्तत्वापत्तिः इत्यनेन सम्बन्धः न च सर्वकारकव्यापार इति न च प्रथमान्तत्वापत्तिः इत्येवमन्वयः नानार्थकतापत्तिः हर्यादिपदेष्विव शक्यतावच्छेदकानामपि नानात्वात् तदापत्तिः नानात्वं नानार्थकत्वं नाम कदा इति चेत् शक्यतावच्छेदकं भिन्नम् एकपदनिरूपित शक्यतावच्छेदकं यदि भिन्नं भिन्नं भवति तर्हि तस्य पदस्य नानार्थकत्वम् एवं सामान्यतः स्वीक्रियते हरिः इति पदनिरूपित शक्यतावच्छेदकं सिंहत्वमपि भवति एवञ्च तत्र विष्णुत्वमपि भवति अश्वत्वम् इन्द्रत्वम् इत्यादयः अपि धर्माः तत्र शक्यतावच्छेदकभूताः भवन्ति अतः शक्यतावच्छेदकभेदः तत्पदं तादृशशक्यतानिरूपकं यत्पदं तत् एकं यत्पदं तत् नानार्थकम् इत्युच्यते यथा हर्यादिशब्दानां नानार्थकत्वं तद्वत् धातोः अपि नानार्थकत्वं स्यादित्येवं किञ्च अपरं प्रथमान्तत्वापत्तिरिति प्रथमान्तत्वापत्तिः एकः नास्ति प्रथमान्तत्वापत्तिरिति सर्वकारकनिष्ठव्यापाराणामपि धातूपात्ततया तदुपात्तव्यापाराश्रयत्वरूपकर्तृत्वापत्तौ तेषां तिङा अभिधानात् अभिहिते प्रथमायां तत्त्वापत्तिः प्रथमान्तत्वं कथं भवति इति निरूपणम् अत्र कृतमस्ति कथं प्रथमान्तत्वम् इत्येवं सर्वेषां कारकाणां ये व्यापाराः सर्वकारकनिष्ठाः ये व्यापाराः वर्तन्ते अतः सर्वकारकनिष्ठव्यापाराणामपि धातुना बोधः यदि स्वीक्रियते तर्हि तदुपात्तव्यापाराश्रयत्वरूपं कर्तृत्वं नाम किं धातुपात्तप्रधानभूतव्यापाराश्रयत्वम् इत्येवं रीत्या तर्हि धातुना सर्वे व्यापाराः सकलकारकनिष्ठाः सर्वे व्यापाराः यदि बुध्यन्ते तर्हि तेषां सर्वेषामपि कर्तृत्वं तिङ अभिहितमस्ति इति कृत्वा अभिधानात् प्रथमा तत्र भवेदेव इत्येवं दूषणमस्ति दूषणं न इत्येवं शङ्का अस्ति तथा च चैत्रः स्थाली तण्डुलः काष्ठानि पचति इति प्रयोगापत्तिः इति भव चैत्रः स्थाल्यां तण्डुलं काष्ठीः पचति इति वक्तव्ये एवं सर्वं प्रथमान्ततया प्रयुक्तं भवेत् इत्येवं नानार्थकतां धातोरभ्युपगम्य सर्वेषां प्रथमान्तत्वं वारयति एतावता नानार्थकत्वरूपदोषः उक्तः सः वार्यते नाम तद् वार्यते न तत् स्वीक्रियते सर्वेषां प्रथमान्तत्वं वार्यते पूर्वम् अंशद्वयम् उक्तं नानार्थकत्वम् आपद्यते सर्वेषां प्रथमान्तत्वं च स्यादिति तत्र प्रथमं स्वीक्रियते एव इष्टापत्तिरेव तत्र द्वितीयं तु वार्यते इत्येवं नानार्थकतां धातोः अभ्युपगम्य सर्वेषां प्रथमान्तत्वं वारयति नानार्थत्वेपि इति व्यापाराणां व्यापारत्वेन सामान्यरूपेण वाच्यत्वस्वीकारे अपि फलांशमादाय नानार्थत्वस्य दुष्परिहार्यतया तत्र इष्टापत्तिरेव शरणम् इति तात्पर्यं किमर्थं नानार्थत्वं स्वीक्रियते दूषरीत्या उक्तं तद् अङ्गीक्रियते इति किमर्थम् उच्यते इति चेत्
भवदुक्तरीत्या नानार्थत्वम् इति न, तत्र अस्माकं पक्षः फलं व्यापारः इति द्वयमस्ति, तर्हि नानार्थत्वमस्ति एव। तर्हि भवद्दूषणं सर्वे तत्त्वेन बुध्यन्ते इति कृत्वा नानार्थत्वमिति न, तत्त्वेन न बुध्यन्ते, व्यापारत्वेन व्यापारः बुध्यते चेदपि नानार्थत्वमस्ति एव, यतोहि फलमपि फलत्वेन अर्थः अस्ति एव, अतः नानार्थत्वं तु अस्ति एव, अत्र पूर्वप्रभृति अस्ति एव, अतः इदमपि तत्त्वेनैव बोधः लोकानुभवसिद्धः स्वीक्रियते इत्येवं। व्यापाराणां व्यापारत्वेन सामान्यरूपेण वाच्यत्वं स्वीक्रियते चेदपि फलांशमादाय नानार्थत्वं दुष्परिहार्यमेव, परिहर्तुमेव न शक्यते। फलत्वेन फले व्यापारत्वेन व्यापारे पृथक् शक्तिः पूर्वं निरूपिता एव अस्ति, अतः तत्र नानार्थत्वं वारयितुमेव न शक्यते। अतः पुनः तत्त्वेन लोकानुभवसिद्धबोधः उपपादयितुं शक्यते कृत्वा तत्त्वेनैव बोधः स्वीक्रियते, अतः अत्र इष्टापत्तिरेव शरणम् इति भावः, अतः दूषणमिदं न भवति। किञ्च इदानीं प्रथमान्तत्वं सर्वेषां कारकाणां स्यादित्येदुक्तं, तद्वारयितुं शक्यते। कथं? यत्कारक इत्यादि तत्र रीत्या तद्वारणं कृतमस्ति। यत्कारकनिष्ठव्यापाराणामित्यर्थः, यदा यत्र यस्मिन् वाक्ये बोधः धातुतः बोधः विवक्षितः तदा तत्काले इति तस्यैव इदानीं कर्तृत्वम् अभिहितं भवति इत्यग्रे वक्तव्यं। तत्र मध्ये दृष्टान्तः अस्ति, तदादाविव बुद्धिस्थस्य इत्येवं, तत्र सर्ववादिसम्मतत्वादाः तदादौ इव बुद्धिस्थस्य इति। तथा च यदीयः व्यापारः धातुना अभिधीयते तदा सः कर्ता, तद्दशायाम् अन्यकारकव्यापाराणां धातुना अनभिधानात् करणादिकारकप्रयुक्तकार्याणि प्रवर्तन्ते इति भावः। यदीयव्यापारः धातुना अभिधीयते, चैत्रवृत्तिव्यापारः धातुना यदा अभिधीयते तदा चैत्रः कर्ता भवति। तद्दशायाम् अन्यकारकव्यापाराणां काष्ठं स्थाली इत्यादि ओदनादि कारकाणां ये व्यापाराः तेषां धातुना अभिधानमेव नास्ति इति कृत्वा धातुपात्तव्यापाराश्रितरूपं कर्तृत्वं तत्र वक्तुं न शक्यते। तर्हि तत्र अभिधानं नास्ति इति कृत्वा करणादिकारकप्रयुक्तकार्याणि तत्र प्रवर्तन्ते एव इति भावः। तदा तत्कारकस्यैव च तदा प्रथमान्तत्वम् इति। अत एव स्थालीपचति इति प्रयोगोऽपि विवक्षायां सङ्गच्छते इत्येवम्। अत एव निरुक्तव्यवस्थाया स्वीकारादेव स्थालीपचति इति तण्डुलधारणरूपस्थालीव्यापारस्यैव धात्वर्थत्वेन विवक्षणात् तस्याः कर्तृत्वम् उपपद्यते। यत्कारकव्यापारस्यैव यदा विवक्षा धातुना इति चेत् तण्डुलस्य धारणम् इति यः व्यापारः तत् स्थालीगतव्यापारः, सः धात्वर्थत्वेन यदा विवक्ष्यते तत्काले तादृशव्यापाराश्रितरूपं कर्तृत्वं स्थालीनिष्ठम् आख्यातेन अभिहितमस्ति इति कृत्वा अभिहितत्वादेव स्थाली इत्यत्र प्रथम उपपादयितुं शक्यते इत्येवम्। अतः तस्याः कर्तृत्वम् उपपादयितुं शक्यते। तद्भिन्नकारकनिष्ठव्यापारस्य धात्वर्थत्वे तस्य कर्तृत्वं स्थाल्याः अधिकरणत्वमेव, स्थाल्यां काष्ठानि पचन्ति इति प्रयोगः तत्काले भवति। तद्भिन्नकारकनिष्ठव्यापारस्य तद्भिन्नकारकमस्ति काष्ठं, काष्ठगतव्यापारः यदा विवक्ष्यते धात्वर्थत्वेन यदा विवक्ष्यते तद्व्यापारस्य धात्वर्थत्वे अङ्गीक्रियमाणे तस्य कर्तृत्वं, तस्य कारकस्य कर्तृत्वं भवति। इदानीं काष्ठवृत्तिव्यापारः तत्र ज्वलनसम्पादनादि अग्निनिष्पत्तिः इत्येवं रीत्या व्यापारः, ज्वालोत्पत्तिः इत्येवं रीत्या व्यापारः, तादृशव्यापारः धातुना तत्र यदा विवक्षितः अस्ति तादृशव्यापारः यदा तत्र विवक्ष्यते विवक्षितः भवति इति कृत्वा एकनिमिषम्, तादृशव्यापारः तत्र धातुना विवक्षते अस्ति इति कृत्वा तद्व्यापाराश्रितरूपं कर्तृत्वं काष्ठानां भवति। तादृशकर्तृत्वं तत्र कर्तृप्रत्ययेन अभिहितमस्ति इति कृत्वा काष्ठानां प्रथमा उपपादयितुं शक्यते। अतः काष्ठानां प्रथमा भवति। काष्ठैः पचन्ति इति न, काष्ठानि पचन्ति इत्यपि प्रयोगः, परन्तु स्थालीगतव्यापारः तत्र न विवक्षितः, अतः न विवक्षितः इति कृत्वा तदाश्रितरूपं कर्तृत्वम् आख्यातेन न बुद्धमस्ति इति कृत्वा स्थाल्याम् इति सप्तमी प्रयोगः सुलभतया उपपादयितुं शक्यते एव, अतः अनुपपत्तिर्नास्ति इत्येवम्। निगमयति अत इति दोषाभावादित्यर्थः। अनन्तरम् अतः सर्वोऽपि व्यापारः धात्वर्थः, यस्मात् दोषो नास्ति तस्मात् सर्वोऽपि व्यापारः धात्वर्थः इति स्वीकर्तुं शक्यते। सर्वोऽपि नाम शरीरनिष्ठः भूतकारादिः, आत्मनिष्ठयत्नश्च।
एवञ्च यत्र यत्नः आख्यातार्थः इति नैयायिकमीमांसकानां मतमयुक्तम् इति भावः। यतोहि स धातुनैव लभ्यते, तर्हि किम् आख्यातेन यत्नः बुध्यते इति यन्मतं नैयायिकमीमांसकयोः तन्न युज्यते। नन्वेवं तिङः अर्थाभावापत्तिः, तिङः यत्नः अर्थः इति यदि न स्वीक्रियते तर्हि तिङः कः अर्थः, अर्थः एव कश्चन न स्यात् इत्येवं चेत् तत्र एकत्वं तु एकवचनस्य अर्थः, कालस्तु लट् इत्यस्य अर्थः, तिङः अर्थः कः इति प्रश्नः जायते। अतः आख्यातार्थस्तु इति यगादि इति आदिना चिणः ग्रहणं, सार्वधातुके यक् इति सूत्रविहितः यग्विकरणः, चिण् भावकरणो इति सूत्रविहितः चिण् विकरणः इत्येवम्। अनयोः समभिव्याहारे सकर्मकधातु प्रकृतिक आख्यातार्थः कर्म इत्येवं। तत्र कदा कर्म भवति इत्येवं तत्र निरूपणं कृतमस्ति। तेन पच्यते तण्डुलस्वयमेव अपाचि तण्डुलस्वयमेव इत्यादौ कर्मकर्तरि यक्चिणोः सत्त्वेऽपि आख्यातार्थः न कर्म किन्तु कर्तैव इति बोध्यम्। सकर्मकधातु प्रकृतिक आख्यातार्थः कर्म इत्युक्तं। केवलं यक् समभिव्याहारे कर्म इति यदि उच्यते, पच्यते तण्डुलस्वयमेव इत्यत्रापि यक् समभिव्याहारः अस्ति, तत्र तु आख्यातेन कर्म न बुध्यते, कर्तैव बुध्यते। अतः तत्र उक्तं सकर्मकधातु प्रकृतिक आख्यातार्थः कर्म भवति। कदा? अनयोः समभिव्याहारे, चिण् एवञ्च यक् इत्यादि समभिव्याहारे सकर्मकधातु प्रकृतिक आख्यातार्थः कर्म। पच्यते इत्यस्मिन् स्थले अकर्मक, अत्र कर्मणः विवक्षा नास्ति, कर्मणः कर्तृत्वविवक्षा अस्ति। कर्मणः कर्मत्वविवक्षां त्यक्त्वा कर्तृत्वविवक्षां स्वीकृत्य अयं प्रयोगः अस्ति। अतः अयम् अकर्मकधातुर्जातः। अतः अत्र यक् समभिव्याहारः अस्ति चेदपि कर्म न बुध्यते। अतः अपाचितण्डुलस्वयमेव इत्यपि कर्मकर्तृप्रयोगः अस्ति। तस्मिन् यक्चिणोः सत्त्वेऽपि आख्यातार्थः न कर्म। अतः यगादिसमभिव्याहारे कर्म इत्युच्यते चेत् शमः। अतः यगादिसमभिव्याहृत सकर्मकधातु यक् सकर्मकधातु इत्येतदुभयसमभिव्याहारे कर्म इत्येवं वक्तव्यं भवति, किन्तु कर्तैव इति बोध्यं तस्मिन् स्थले, पच्यते इत्यस्मिन् स्थले। शबादीति आदिना श्यन् श्नमादीनां ग्रहणं, भावलकारे आह अकर्मकेति। अकर्मकधातूत्तर प्रत्ययेन तत्र बुध्यते, भावः बुध्यते इत्येवं। तेन सकर्मकधातूत्तरं पच्यते तण्डुलश्चैत्रेण इत्यादौ यगादिसत्त्वेऽपि भावस्य न आख्यातद्योत्यत्वम्। अकर्मक इति पदबलात् एतत् लभ्यते। सकर्मकधातूत्तरकालेऽपि यग् अस्ति, अकर्मकधातूत्तरमपि यग् भवति, सकर्मकधातूत्तरमपि यद् भवति। यदा अकर्मकधातूत्तरकाले यः प्रत्ययः तत्र भावः बुध्यते इत्येवम्। अतः अत्र सकर्मकधातुरस्ति, पच्यते इति प्रकृते इदानीं कर्मसम्बन्धित्वेन विवक्षा अस्ति इति कृत्वा सकर्मकधातुः अस्ति। स्थलभेदेन सकर्मकत्वम् अकर्मकत्वं विद्यते। पच्यते तण्डुलः इति अकर्मकः, पच्यते तण्डुलस्वयमेव इति अकर्मकधातुः, पच्यते तण्डुलश्चैत्रेण इति सकर्मकधातुः। अतः सकर्मकधातुत्तर यः प्रत्ययः अस्ति इति कृत्वा तत्र कर्म बुध्यते इति। यगादिसत्त्वेऽपि भावस्य न आख्यातद्योत्यत्वम्। अतः अत्र भावो न बुध्यते, अपि तु कर्मैव बुध्यते, किन्तु कर्मैव तदर्थः इति बोध्यम्। अत्र अर्थे मानवाः लः कर्मणि इत्यादि सूत्रमेव अत्र प्रमाणम् इति। फलाश्रयः कर्म, व्यापाराश्रयः कर्ता। तत्र फलव्यापारयोर्धातुलभ्यत्वेन आश्रयमात्रमाख्यातार्थः। आश्रयत्वञ्च शक्यतावच्छेदकम् अखण्डोपाधिरूपम्। तत्र कर्म नाम किं? फलाश्रयः। तण्डुलः कर्म अस्ति, फलाश्रय विक्लित्याश्रयः अस्ति। कर्ता नाम व्यापाराश्रयः, चैत्रः व्यापारादिकं करोति, व्यापाराश्रयः कर्ता। तत्र फलव्यापारयोर्धातुलभ्यत्वेन, फलं व्यापारः धातुनैव लभ्यते, तर्हि आश्रयमात्रम् अवशिष्टमस्ति इति कृत्वा स एव आख्यातार्थः। आश्रयत्वञ्च शक्यतावच्छेदकं भवति। कर्तृकर्मसाधारण्येन आश्रयत्वं शक्यतावच्छेदकम्, इदम् अखण्डोपाधिरूपमस्ति। एवम् एकत्वादिका संख्या वर्तमानादिः कालश्च तिङर्थः इति। सर्वेषाम् एतेषां सर्वेषां नाम कर्तृकर्मसङ्ख्याकालानां, कर्ता क्वचित् कर्तरि प्रयोगे कर्मणि प्रयोगे कर्म इत्येवं संख्याकालः इत्येतेषां योग्यसम्बन्धेन कर्तुः व्यापारे अन्वये आधेयतासम्बन्धः, कर्मणः फले अन्वये आधेयत्वसम्बन्धः, कालस्य व्यापारान्वये कालिकसम्बन्धावच्छिन्न आधेयत्वसम्बन्धः, एवम् आख्यातार्थसङ्ख्याजास्तदर्थ कर्तृकर्मणोरन्वये आश्रयत्वरूपसम्बन्धः इत्येवं तत्र योग्येन सम्बन्धेन तत्र अन्वयः स्वीकर्तुं शक्यते।
ननु धात्वर्थस्य प्रत्ययार्थे प्रकारत्वमेव अस्तु, अतः भावप्रधानमिति। प्रत्ययार्थप्राधान्य स्मृत्य धात्वर्थस्य अन्यत्र प्राधान्यं भवतु इति चेत् भावप्रधानम् आख्यातमिति स्मृत्य धात्वर्थस्यैव प्राधान्यं बुध्यते इति। तत्र आख्यातमित्यस्ति, आख्यातस्य भावप्राधान्यमुच्यते। तत्र कथम् इदं घटते इति चेत् आख्यातशब्दस्य धातुः एव अर्थः, आख्यायते सर्वप्रधानीभूतः अर्थः अनेन इति व्युत्पत्त्या आख्यातपदं धातुपरम्। आख्यायते बोध्यते सर्वप्रधानीभूतः अर्थः अनेन बोध्यते बुध्यते इति कृत्वा आख्यातमित्यस्य कर्मव्युत्पत्त्या धातुपरत्वमेव, कर्म न करणव्युत्पत्त्या धातुपरत्वं स्वीक्रियते। तेन आख्यातं नाम धातुः, भावप्रधानमित्यस्य भावनापरनामक भावप्रधानकम् इति तदर्थः। नाम धात्वर्थप्रधानकं, धातुः व्यापारप्रधानकं भवति इत्येवं। भावो नाम शुद्धव्यापारः, फलं नास्ति, अतः व्यापारः एव तत्र प्रधानीभूतो भवति धातुना इत्येवं। स्मृत्या का स्मृतिः इति चेत् यास्कवचनमस्ति इति। आख्यातार्थं प्रति इत्यस्य तिङर्थं प्रति इति। तिङि आख्यातपदप्रयोगः दर्शनान्तरीयवासनया। एते मीमांसकाः नैयायिकाः आख्यातं तिङि आख्यातप्रयोगं कुर्वन्ति, मीमांसकनैयायिकयोस्तथा प्रयोगः अस्ति। तद् दर्शनान्तरे अस्ति, अस्माकं तु तथा प्रयोगः नास्ति। आख्यातं नाम धातुः इत्येव भवति इति। तन्वयं प्रत्ययार्थः प्रधानमिति स्मृतिरस्ति, तस्य का गतिः इति चेत् इति वचनेन प्रत्ययार्थस्य प्राधान्यावगतेः कथं प्रकृत्यर्थव्यापारस्य विशेष्यत्वम् इत्यतः प्रत्ययार्थेति। अनया तु एतद् अवगम्यते, प्रकृत्यर्थस्य प्रत्ययार्थेव अन्वयः वक्तव्यः, तत्कालेव विशेष्यत्वरूपं प्राधान्यं प्रत्ययार्थस्य वक्तुं शक्यते इति जिज्ञासायाम् इयं सङ्कुचिता भवति, सामान्यविषयकत्वात् सावकाशत्वाच्च सुबादिविषयतया सङ्कुचिता भवति। भावप्रधानमिति विशेषस्मृत्यनुरोधेन भावप्रधानम् आख्यातमित्यत्र आख्यातरूपविशेषतः तत्र बोधः अस्ति इति कृत्वा विशेषस्मृतिः, प्रत्ययार्थप्रधानमित्यत्र सामान्यरूपेण उपाधानमस्ति इति कृत्वा सामान्यस्मृतिः। अतः सामान्यस्मृतेः सङ्कोचः आत्मकः बाधः स्वीकर्तुं शक्यते। अतः विशेषस्मृत्यनुरोधेन प्रत्ययार्थप्रधानम् इति स्मृतिः तिङ्प्रत्यय अतिरिक्त प्रत्ययविषयकतया सङ्कोच्यते, अतः न तद्विरोधः। तिङ्प्रत्यय अतिरिक्तः प्रत्ययः कः? सुबादिप्रत्ययः, तद्धितप्रत्ययः, अनन्तरम् एते कृत् प्रत्ययाः ये वर्तन्ते तत् विषयत्वेन इयं स्मृतिः सङ्कोचिता भवति। अतः अस्याः स्मृतेः अवच्छेदकावच्छेदेन बाधो नास्ति, सङ्कोचात्मकः बाधस्तु अस्ति एव, दोषो नास्ति, यतोहि सामान्यविशेषभावस्थले सङ्कोचात्मकः बाधः स्वीक्रियते एव। तया सुकृत् तद्धितविषये प्रत्ययार्थस्य प्राधान्यं प्रतिपाद्यते, तया नाम प्रत्ययार्थः प्रधानमिति स्मृत्या इति वैयाकरणाः दीक्षितकौण्डभट्टादिनः एवं वदन्ति इत्येवं रूपेण वैयाकरणमतानुरोधेन तत्र धातोः अर्थः कः इत्येवं विचारः सम्पन्नः। तस्य दूषणमग्रे क्रियते, तदपि न इत्येवं तदग्रिमकक्षायां पश्यामः। नमस्कारः।